shivat manakam shirutarupam jayet shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet Shuddhaspatika sankasham drinetram panjavatrakam gangadharam dashabhujam sarvabharanabhushitam nilagrivam shashankarkam nagayajnopapidinam vyatrajarmottariyanjavarenyamabhayapradam om aksaratmanakam shivatmanakam shirutarupam jayet
शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काग्रम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिक सङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम्
पुरोहितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घाशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम्
यात्रोत्तरीयन्द्रवरेन्द्रमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम् अक्षात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयन्द्रवरेण्यमभयप्रदम्
Shivatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet Shuddhaspatika Sankasham Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvaparanabhushitam Nilagrivam Shashankarvam Nagayajnopapetinam Vyatrajarmottariyanjavarenamabhayapradam Om Akshatmanakam Shivatmanakam Shirudharupam Jhajet
शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् त्रिनेत्रम् पञ्चवक्त्रकम्
गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृणेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम्
Nilagrivam shashankarkam nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakum Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam shashankarkam nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakum Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakum Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam Vyakradharmottariyantavarenamabhayapradam Om Akshatmanakum Shivatmanakam Shriyudharupam Jhayet Shuddhaspatikasankasam Drinetram Panjavatrakam Gangadharam Dashabhujam Sarvabharanabhushitam Nilagrivam Shashankarkam Nagayajnopapetinam
व्याघ्रधर्मोत्तरीयञ्चवरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्गम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ
अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्कार्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अत्वात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत्
शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयम् च वरेण्यमभयप्रदम् ॐ अथात्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्काशम् नृनेत्रम् पञ्चवक्त्रकम्
गंगाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवीतिनं व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अक्षात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्घासं नृनेत्रं पञ्चवक्त्रकम् गंगाधरं दशभुजं सर्वाभरणभूषितम्
नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयं च वरेण्यमभयप्रदम् ॐ अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं नृनेत्रं पञ्चवक्त्रकम् गङ्गाधरं दशभुजं सर्वाभरणभूषितम् नीलग्रीवं शशाङ्कार्कं नागयज्ञोपवेदिनम्
व्याघ्रधर्मोत्तरीयञ्चवरेण्यमभयप्रदम् ओत्मानकम् शिवात्मानकम् श्रीरुद्ररूपम् ध्यायेत् शुद्धस्फटिकसङ्घाशम् नृनेत्रम् पञ्चवक्त्रकम् गङ्गाधरम् दशभुजम् सर्वाभरणभूषितम् नीलग्रीवम् शशाङ्काङ्कम् नागयज्ञोपवेदिनम् व्याघ्रधर्मोत्तरीयञ्चवरेण्यमभयप्रदम्